या इदं श्रिया नित्यं यस्यापि परिकीर्तये नाशुभं प्राप्य नित्यं सौमुद्रय क्षत्रियो विजयी भवेत् वैशोधन समृद्धश्च शूद्रसमवाय धर्मार्थे प्राप्नुया धर्मम् अर्थार्थे च प्राप्नुया कामानमप्नुया कामी प्रजार्थे प्राप्नुया प्रजां भक्तिमान्य सदोत्थाय शुचिसद्गतमानसः सहस्रं वासुदेवस्य नाम एतत् प्रकीर्तये यः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलं श्रियम् आप्नोति श्रेयं प्राप्नोति उत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस्य विद्यते भवत्यरोगो बुद्धिमान् बलरूपगुणान्वितः रोगार्थो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गान्यतिरत्याशो पुरुषः पुरुषोत्तमं सुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेव श्रेयो मर्दो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनं वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नयोपजायते इमं सवमदीयाना श्रद्धा भक्तिसमन्वितः मुञ्चेदात्मा सुखं शान्ति श्रीकृते सुखिनी क्रोधो न समाश्रयं न लोभो न शुभामते भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे कौशचन्द्राकनक्षत्रा कन्दिशो पूर्वबोधली वासुदेवस्य वीर्येण विद्युतः इंद्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकार्यं क्षेत्रं क्षेत्रज्ञ एव च